ॐ नाभ्या आसीदन्तर्क्षगोशीर्ष्णोर्द्योः समवर्तत पद्भ्यां मोमृदिशः श्रोत्रात्तदा लोका अगलपयन् चतुरस्रमण्डलं कृत्वा तद्वर्णैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् प्रोक्षयेत धेनुमुद्रां प्रदर्शयेत ऋतं त्वा सत्येन परिखिञ्चामि नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि शेषोपचारार्थे प्रार्थनापूर्वकं नमस्कारं करोमि। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।